नमः संस्कृताय। प्रियमित्राणि, सम्प्रति वार्ताः श्रूयन्ताम्। मोदिना सह प्यारालिम्पिक्स् क्रीडालुभिः संवादः। नवदेहली। प्रधानी श्री नरेंद्र मोदी प्यारालिम्पिक्स् क्रीडायां भागं गृहीतवद्भिः भारतीय गणक्रीडालुभिः सह संवादम् अकरोत्। प्रतिष्ठिते क्रीडा कार्यक्रमे पदक विजेतृभ्यः प्रतिभागिभ्यः च अभिनन्दनं कृतम्। भारतेन 7 सुवर्ण पदकानि, 9 रजत पदकानि, 13 कांस्य पदकानि च आहत्य 29 पदकानि प्राप्य प्यारालिम्पिक्स् क्रीडायां क्रीडालुभिः सर्वोत्तम प्रदर्शनं कृतम्। सभायां भारतस्य क्रीडा मंत्री मनसुख मांडवीय तथा भारतस्य प्यारालिम्पिक्स् क्रीडा समितेः अध्यक्षः देवेंद्र झाझारिया अपि उपस्थितौ आस्ताम्। आत्मनिर्भर भारतेन रक्षा क्षेत्रे प्रगति। जोधपुर। केंद्र रक्षणा मंत्री श्री राजनाथ सिंह मित्र राष्ट्राणां विकसित वैश्विक प्रत्याह्वानं दृष्ट्वा प्रतियोगितां नूतनतया उन्नतिं कुर्वन्तु इति आह्वानं प्रादात्। रक्षणा सचिवः सितंबर मासस्य 12 दिनाङ्के जोधपुरे बृहत्तमस्य बहुपक्षीयस्य रक्षणा वायुव्यायामस्य तरंग शक्ति नाम्नि आयोजितस्य कार्यक्रमस्य वायु प्रदर्शनस्य संदर्भे एवं अकथयत्। राजनाथ सिंह स्पर्धायाः संघर्षस्य च विश्वे भारतस्य उद्देश्यम् एकतो एकीकरणम् एकतः प्रगतिः च वर्तेते। भारतं शास्त्राणि वेदिकाः विमानानि च स्वदेशे निर्माणं कृत्वा प्रगतिम् असाधयत्। तथा च लघुयुद्ध विमानं संवेदकाः राडारः वैद्युतक युद्धम इति आदिषु क्षेत्रेषु बहुधा आत्मनिर्भरं जातम्। भारतं न केवलं रक्षा क्षेत्रे आत्मनिर्भरं भवति अपितु प्रायः 90 देशेभ्यः रक्षा साधनानां निर्यातम् अपि कुर्यात्। रक्षा साधनानां निर्यातम् अपि कुर्वत् अस्ति इति अवदत्। प्रधानिना पत्राभिनन्दनम्। नवदेहली। सद्यः प्यारिस् ओलिम्पिक्स् क्रीडाकूटं समाप्तं तथा भारतस्य हाकी क्रीडनाय लक्ष्यपालकः श्रीजेशः निवृत्तिम् अघोषयत्। एतस्य भारतस्य कनिष्ठवयस्कानां गणे प्रशिक्षकः सञ्जातः। प्रधानी पत्रं विलिख्य भवान् हाकी क्रीडनाय निवृत्तिम् अघोषयत्, परं भारतीय हाकी कृते भवतः स्मरणीय योगदानाय हृत्पूर्वकानि अभिनन्दनानि इति प्रधानी नरेंद्र मोदी लिखित पत्रे अभ्यनन्दत्। एतत् पत्रम् एक्स सामाजिके माध्यमे प्रसृतवान्। श्रीजेशः प्रधानिने पत्रं दृष्ट्वा सन्तुष्टः। हाकी मम जीवनं, हाकी क्रीडायां भारतम् इतोपि औन्नत्यं साधयितुम् अहं योगदानं करोमि इति अलिखत्। राहुलं विरुद्ध्य सिक्खैः प्रतिभटना। नवदेहली। भारते सिख जनेभ्यः धार्मिकं स्वातन्त्र्यं नास्ति इति कांग्रेस नायक राहुल गांधी अमेरिकायाम् अवदत्। एतत् कथनं विरुध्य भारतीय जनता पक्षस्य सिख घटकः बुधवासरे राष्ट्रराजधान्यां प्रतिभटनाम् अकरोत्। विज्ञान भवनात् सोनिया गांधी निवासपर्यन्तं प्रतिभटना यात्रां कृतवन्तः प्रतिभटनाकर्तारः। भारतीय जनता पक्षस्य प्रशासने वयम् अत्यन्तं सुरक्षितरूपेण वर्तामहे। राहुलः स्वकथनाय क्षमां याचेत। राहुलः विदेशे देशविरोधी वाक्यानि कथयन् अस्ति इति आक्षेपम् अकुर्वत्। गणेश पूजायां प्रधानी। नवदेहली। बुधवासरे प्रधानी नरेंद्र मोदी भारतस्य मुख्य न्यायमूर्तेः डी.वाई. चन्द्रचूडवर्यस्य गृहे प्रवृत्तायां श्रीगणेशपूजायां भागी भूत्वा आर्तिक्यम् अकरोत्।
तदा चंद्रचूड कुटुंबस्य सदस्या आसन्। श्रीनगरे संचरणे भीतिः आसीत्। नवदेहली प्राक्तन केन्द्रगृह सचिव कांग्रेस नायक सुशील कुमार सिंधे अहम यदा गृह सचिवो आसम तदा काश्मीर राज्यस्य श्रीनगरस्य रक्तचतुष्कोणं गतवान्। तत्र अटितुं भयम् आसीत् इति अवदत्। स्वस्य जीवनचरित्रं 5 डिकेड्स इन पॉलिटिक्स राजकीय क्षेत्रे 5 दशकानि इति पुस्तकस्य विमोचने भाषितवान्। सिन्धेवर्य मम गृह सचिवस्य अवधौ शिक्षणतज्ञः विजयदार श्रीनगरस्य लाल चौक समीपे भाषणं कर्तुम् असूचयत्। तदा उग्राणां पीडाधिका आसीत् इति सर्वत्र सञ्चरणं कर्तुम् असूचयत्। तत्र सन्दर्शने महत् भयं। प्रियमित्राणि, अग्रे वयं पुनः नूतनवार्तां लोहपट्टिको ध्वस्ताय प्रयत्नः। जयपुर उत्तर प्रदेशे रैल लोहपट्टिकां परिवर्तयितुं दुष्टाः दुष्कृत्यम् अकुर्वन् एवं इदानीं राजस्थाने तादृशः प्रयत्नो दृष्टः। अजमेर समीपं वस्तुप्रेषण रैलयान मार्गे दुष्कर्मिणो यूजलेप इष्टका स्थापयित्वा वस्तु वहनयानस्य मार्गं परिवर्तयितुं प्रायतन्तः। भानुवासरे मध्यरात्रो सरदना बंगनिष्ठानकयोः मध्ये रैल पट्टिकायां स्थापितं यूज लेप इष्टका रैलयान अर्थात सीमेंट ब्लॉक इति रैलयानं घट्टनम् अकरोत्, परं कापि दुर्घटना न सञ्जाता। आरक्षकाः दुष्कर्मिणाम् अन्वेषणे निरताः। सद्य उत्तर प्रदेशे कालिंदी वेगी रैल गमन मार्गे लोहपट्टिकायां दुष्कर्मिणा अनिलकोशं पेट्रोल कूपीम् अग्निपेटिकां स्थापयन् रैलयानम् अनिलकोशम् अघटयत्, परं लोहपट्टिकातः पृथक् नाभवत्। प्रियमित्राणि, अग्रिम वार्तां पुनः। वृद्धिं गता अपराध संख्या किं सन्दिशति। कर्णाटके रचितस्य नूतन सर्वकारस्य 15 मासाः व्यतीताः। कन्नड दूरदर्शन वार्तावाहिन्यां प्रसारितं कार्यक्रमं वीक्ष्य इदं जिज्ञास्यते, वृद्धिं गता अपराध संख्या किं सन्दिशति इति। गतेषु 15 मासेषु अपराधिनां च संख्या वृद्धिं गता भाययति, स्वराज्यं बाधते च। यस्मिन् समाजे तेषां संख्या न्यूना जाता स एव समाजो वस्तु योग्य इति। यह आलोचना क्रमः तोस्ति साधुरेव। यावन् मनुष्यास्तावत् अपराधाः भवन्त्येव, अतः अस्मिन् चिन्तायां न कार्या। अस्मिन् चिन्ता न कार्या। सर्वेषु युगेषु अपराधाः अपराधिनश्च आसन् इति केचित् वादान् प्रस्तुवन्ति। यत्र देशे सर्वकारो वा न्यायालया वा दण्डेषु न पातयन्ति तस्मिन् देशे दण्ड्या एव सम्भाविताः भूत्वा सुखं वेदन्ति। उपायेषु दण्डः चतुर्थः तद्भयमेव कलियुगात् बिभेत् अबिभेत् इति मनश्चिन्तयन्ति। रघुवंशस्य राजानो यथापराधदण्डा आसन इति विषय मना संशयते, किंतु यथापराध दण्डैः एव लोकस्थितिः संरक्ष्यते। अपराध संख्यां न्यूनीकर्तुं तीक्ष्ण दण्ड एव अपेक्षते। न्यायदाने यो विलम्बः सोऽपि दण्डने अन्तरायो भवति। योगीवत् तीक्ष्ण दण्डेन भवितव्यम् इति बहवो अभिप्रायन्ते, किन्तु जनता तमपि न जापयत्। तत्रापि कुटिला राजनीतिरेव विजयते। अपराधिनां च संख्या वृद्धिं गता चिन्त्यैव भवति। मोदी निर्मितं भारतं न केवलं विकसितं भवतु, वस्तुं योग्यम् अपि भवति। प्रियमित्राणि, सम्प्रति वार्ताः सर्वाः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। नमो नमः।